अथैकोनषष्टितमः सर्गः। तस्मिन् हते राक्षससैन्यपाले प्लवङ्गमानामृषभेण युद्धे भीमायुधम् सागरवेगतुल्यम् विदुद्रुवे राक्षसराजसैन्यम्। गत्वा तु रक्षोऽधिपतेः शशंसुः सेनापतिम् पावकसूनुशस्तम्। तच्चापि तेषाम् वचनम् निशम्य रक्षोऽधिपः क्रोधवशम् जगाम। सङ्ख्ये प्रहस्तम् निहतम् निशम्य क्रोधार्दितः शोकपरीतचेताः। उवाच तान् राक्षसयूथमुख्यानिन्द्रो यथा निर्जरयूथमुख्यान्। नावज्ञारिपवे कार्यायैरिन्द्रबलसादनः। सूदितः सैन्यपालो मे सानुयात्रः स कुञ्जरः। सोऽहम् रिपुविनाशाय विजयाय विचारयन् स्वयमेव गमिष्यामि रणशीर्षम् तदद्भुतम्। अद्य तद्वानरानीकम् रामम् च सह लक्ष्मणम् निर्दहिष्यामि बाणौघैर्वनम् दीप्तैरिवाग्निभिः। अद्य सन्तर्पयिष्यामि पृथिवीम् कपिशोणितैः। स एव मुक्त्वा ज्वलनप्रकाशम् रथम् तुरङ्गोत्तमराजियुक्तम् प्रकाशमानम् वपुषा ज्वलन्तम् समारुरोहामरराजशत्रुः। सशङ्खभेरीपणवप्रणादैरास्फोटितक्ष्वेडितसिंहनादैः। पुण्यैस्तवैश्चापि सुपूज्यमानस्तदा ययौ राक्षसराजमुख्यः। सशैलजीमूतनिकाशरूपैर्मांसाशनैः पावकदीप्तनेत्रैः। बभौ वृतो राक्षसराजमुख्यो भूतैर्वृतो रुद्र इवामरेशः। ततो नगर्याः सहसा महौजा निष्क्रम्य तद्वानरसैन्यमुग्रम्। महार्णवाभ्रस्तनिदम् ददर्श समुद्यतम् पादपशैलहस्तम्। तद्राक्षसानीकमतिप्रचण्डमालोक्य रामो भुजगेन्द्रबाहुः। विभीषणम् शस्त्रभृताम् वरिष्ठमुवाच सेनानुगतः पृथुश्रीः। नानापताकाध्वजछत्रजुष्टम् प्रासासिशूलायुधशस्त्रजुष्टम्। कस्येदमक्षोभ्यमभीरुजुष्टम् सैन्यम् महेन्द्रोपमनागजुष्टम्। ततस्तु रामस्य निशम्य वाक्यम् विभीषणः शक्रसमानवीर्यः। शशंस रामस्य बलप्रवेकम् महात्मनाम् राक्षसपुङ्गवानाम्। योऽसौ गजस्कन्धगतो महात्मा नवोदितार्कोपमताम्रवक्त्रः। सङ्कम्पयन्नागशिरोऽभ्युपैति ह्यकम्पनम् त्वेनमवेहि राजन्। योऽसौ रथस्थो मृगराजकेतुर्धुन्वन्धनुः शक्रधनुः प्रकाशम्। करीव भात्युग्रविवृत्तदंष्टः स इन्द्रजिन्नाम वरप्रधानः। यश्चैष विन्ध्यास्तमहेन्द्रकल्पो धन्वीरथस्थोऽतिरथोऽतिवीरः। विस्फारयंश्चापमतुल्यमानम् नाम्नातिकायोऽतिविवृद्धकायः। योऽसौ नवार्कोदितताम्रचक्षुरारुह्य घण्टानि नदप्रणादम्। गजम् खरम् गर्जति वै महात्मा महोदरो नाम स एष वीरः। योऽसौ हयम् काञ्चन चित्रभाण्डमारुह्य सन्ध्याभ्रगिरिप्रकाशम्। प्रासम् समुद्यम्य मरीचिनद्धम् पिशाच एषोऽशनितुल्यवेगः। यश्चैष शूलम् निशितम् प्रगृह्य विद्युत्प्रभम् किङ्करवज्रवेगम्। वृषेन्द्रमास्थाय शशिप्रकाशमायाति योऽसौ त्रिशिरा यशस्वी। असौ च जीमूतनिकाशरूपः कुम्भः पृथिव्यूढसुजातवक्षाः। समाहितः पन्नगराजकेतुर्विस्फारयन् याति धनुर्विधुन्वन्। यश्चैष जाम्बूनदवज्रजुष्टम् दीप्तम् सधूमम् परिघम् प्रगृह्य। आयाति रक्षो बलकेतुभूतो योऽसौ निकुम्भोद्भुतघोरकर्मा। यश्चैष चापासि शरौघजुष्टम् पताकिनम् पावकदीप्तरूपम्। रथम् समास्थाय विभात्युदग्रो नरान्तकोऽसौ नगशृङ्गयोधी। यश्चैष नानाविधघोररूपैर्व्याघ्रोष्ट्रनागेन्द्रमृगाश्ववक्त्रैः। भूतैर्वृतो भाति विवृत्तनेत्रैर्योऽसौ सुराणामपि दर्पहन्ता। यत्रैतदिन्दुप्रतिमम् विभाति छत्रम् सितम् सूक्ष्मशलाकमग्र्यम्। अत्रैष रक्षोऽधिपतिर्महात्मा भूतैर्वृतो रुद्र इवावभाति। असौ किरीटी चलकुण्डलास्यो नगेन्द्रविन्ध्योपमभीमकायः। महेन्द्रवैवस्वतदर्पहन्ता रक्षोऽधिपः सूर्य इवावभाति। प्रत्युवाच ततो रामो विभीषणमरिन्दमः। अहो दीप्तमहातेजा रावणो राक्षसेश्वरः। आदित्य इव दुष्प्रेक्ष्यो रश्मिभिर्भाति रावणः। न व्यक्तम् लक्षये ह्यस्य रूपम् तेजः समावृतम्। देवदानववीराणाम् वपुर्नैवम् विधम् भवेत्। यादृशम् राक्षसेन्द्रस्य वपुरेतद्विराजते। सर्वे पर्वतसङ्काशाः सर्वे पर्वतयोधिनः। सर्वे दीप्तायुधधरा योधास्तस्य महात्मनः। विभाति रक्षो राजोऽसौ प्रदीप्तैर्भीमदर्शनैः। भूतैः परिवृतस्तीक्ष्णैर्देहवद्भिरिवान्तकः। दिष्ट्यायमद्य पापात्मा मम दृष्टिपथम् गतः। अद्य क्रोधम् विमोक्ष्यामि सीताहरणसम्भवम्। एवमुक्त्वा ततो रामो धनुरादाय वीर्यवान्। लक्ष्मणानुचरस्तस्थौ समुद्धृत्य शरोत्तमम्। ततः स रक्षोऽधिपतिर्महात्मा रक्षांसि तान्याह महाबलानि। द्वारेषु चर्यागृहगोपुरेषु सुनिर्वृतास्तिष्ठत निर्विशङ्काः। इहागतम् माम् सहितम् भवद्भिर्वनौकसश्छिद्रमिदम् विदित्वा। शून्याम् पुरीम् दुष्प्रसहाम् प्रमथ्य प्रदर्शयेयुः सहसा समेताः। विसर्जयित्वा सचिवांस्ततस्तान् गतेषु रक्षस्सु यथा नियोगम्। व्यदारयद्वानरसागरौघम् महाशशः पूर्णमिवार्णवौघम्। तमापतन्तम् सहसा समीक्ष्य दीप्तेषु चापम् युधि राक्षसेन्द्रम्। महत्समुत्पाट्य महीधराग्रम् दुद्रावरक्षोऽधिपतिम् हरीशः। तच्छैलशृङ्गम् बहुवृक्षसानुम् प्रगृह्य चिक्षेप निशाचराय। तमापतन्तम् सहसा समीक्ष्य चिच्छेदबाणैस्तपनीयपुङ्खैः। तस्मिन् प्रवृद्धोत्तमसानुवृक्षे शृङ्गे विदीर्णे पतिते पृथिव्याम्। महाहिकल्पम् शरमन्तकाभम् समादधे राक्षसलोकनाथः। सतम् गृहीत्वा निलतुल्यवेगम् सविस्फुलिङ्गज्वलनप्रकाशम्। बाणम् महेन्द्राशनितुल्यवेगम् चिक्षेप सुग्रीववधाय रुष्टः। ससायको रावणबाहुमुक्तः शक्राशनिप्रख्यवपुः प्रकाशम्। सुग्रीवमासाद्य बिभेदवेगाद्गुहेरिता क्रौञ्चमिवोग्रशक्तिः। ससायकार्तो विपरीतचेताः कूजन् पृथिव्यान्निपपात वीरः। तम् वीक्ष्य भूमौ पतितम् विसंज्ञम् नेदुः प्रहृष्टायुधि यातु धानाः। ततो गवाक्षो गवयः सुषेणस्त्वथर्षभो ज्योतिमुखो नलश्च। शैलान् समुत्पाट्य विवृद्धकायाः प्रदुद्रुवुस्तम् प्रति राक्षसेन्द्रम्। तेषाम् प्रहारान् स चकारमोघान् रक्षोऽधिपो बाणशतैः शिताग्रैः। तान् वानरेन्द्रानपि बाणजालैर्बिभेदजाम्बूनदचित्रपुङ्खैः। ते वानरेन्द्रास्त्रिदशारिबाणैर्भिन्नानि पेतुर्भुवि भीमकायाः। ततस्तु तद्वानरसैन्यमुग्रम् प्रच्छादयामास स बाणजालैः। ते वध्यमानाः पतिताश्च वीराणानद्यमाना भयशल्यविद्धाः। शाखामृगा रावणसायकार्ता जग्मुः शरण्यम् शरणम् स्म रामम्। ततो महात्मा स धनुर्धनुष्मानादाय रामः सहसा जगाम। तम् लक्ष्मणः प्राञ्जलिरभ्युपेत्य उवाच रामम् परमार्थयुक्तम्। काममार्य सुपर्याप्तो वधायास्य दुरात्मनः। विधमिष्याम्यहम् चैतमनुजानीहि माम् विभो। तमब्रवीन्महातेजा रामः सत्यपराक्रमः। गच्छ यत्र परश्चापि भव लक्ष्मणसंयुगे। रावणो हि महावीर्यो रणेऽद्भुतपराक्रमः। त्रैलोक्येनापि सङ्क्रुद्धो दुष्प्रसह्यो न संशयः। तस्य छिद्राणि मार्गस्व स्वच्छिद्राणि च लक्षय। चक्षुषा धनुषात्मानम् गोपायस्व समाहितः। राघवस्य वचः श्रुत्वा सम्परिष्वज्य पूज्य च अभिवाद्य च रामाय ययौ सौमित्रिराहवे। स रावणम् वारणहस्तबाहुम् ददर्श भीमोद्यत दीप्तचापम्। प्रच्छादयन्तम् शरवृष्टिजालैस्तान् वानरान् भिन्न विकीर्णदेहान्। तमालोक्य महातेजा हनूमान् मारुतात्मजः। निवार्य शरजालानि विदुद्रावस रावणम्। रथम् तस्य समासाद्य बाहुमुद्यम्य दक्षिणम्। त्रासयन् रावणम् धीमान् हनूमान् वाक्यमब्रवीत्। देवदानवगन्धर्वैर्यक्षैश्च सह राक्षसैः। अवध्यत्वम् त्वया प्राप्तम् वानरेभ्यस्तु ते भयम्। एष मे दक्षिणो बाहुः पञ्चशाखः समुद्यतः। विधमिष्यति ते देहे भूतात्मानम् चिरोषितम्। श्रुत्वा हनूमतो वाक्यम् रावणो भीमविक्रमः। संरक्तनयनः क्रोधादिदम् वचनमब्रवीत्। क्षिप्रम् प्रहर निःशङ्कम् स्थिराम् कीर्तिमवाप्नुहि। ततस्त्वाम् ज्ञातविक्रान्तम् नाशयिष्यामि वानर। रावणस्य वचः श्रुत्वा वायुसूनुर्वचोऽब्रवीत्। प्रहतम् हि मया पूर्वमक्षम् तव सुतम् स्मर। एवमुक्तो महातेजा रावणो राक्षसेश्वरः। आजघानानिलसुतम् तलेनोरसि वीर्यवान्। सतलाभिहतस्तेन चचाल च मुहुर्मुहुः। स्थितो मुहूर्तम् तेजस्वी स्थैर्यम् कृत्वा महामतिः। आजघान च सङ्क्रुद्धस्तलेनैवामरद्विषम्। ततः स तेनाभिहतो वानरेण महात्मना। दशग्रीवः समाधूतो यथा भूमितले चलः। सङ्ग्रामे तम् तथा दृष्ट्वा रावणम् तलताडितम्। ऋषयो वानराः सिद्धा नेदुर्देवाः सहासुरैः। अथाश्वस्य महातेजा रावणो वाक्यमब्रवीत्। साधु वानरवीर्येण श्लाघनीयोऽसि मे रिपुः। रावणेनैव मुक्तस्तु मारुतिर्वाक्यमब्रवीत्। धिगस्तु मम वीर्यस्य यत्त्वम् जीवसि रावण। सकृत्तु प्रहरेदानीम् दुर्बुद्धे किम् विकत्थसे। ततस्त्वाम् मामको मुष्टिर्नयिष्यति यमक्षयम्। ततो मारुतिवाक्येन कोपस्तस्य प्रजज्वले। संरक्तनयनो यत्नान् मुष्टिमावृत्य दक्षिणम्। पातयामास वेगेन वानरोरसि वीर्यवान्। हनूमान् वक्षसि व्यूढे सञ्चचाल पुनः पुनः। विह्वलम् तु तदा दृष्ट्वा हनूमन्तम् महाबलम्। रथेनातिरथः शीघ्रम् नीलम् प्रति समभ्यगात्। राक्षसानामधिपतिर्दशग्रीवः प्रतापवान्। पन्नगप्रतिमैर्भीमैः परमर्माभिभेदनैः। शरैरादीपयामास नीलम् हरिचमूपतिम्। सशरौघसमायस्तो नीलो हरिचमूपतिः। करेणैकेन शैलाग्रम् रक्षोऽधिपतये सृजत्। हनूमानपि तेजस्वी समाश्वस्तो महामनाः। विप्रेक्षमाणो युद्धेऽप्सुः सरोषमिदमब्रवीत्। नीलेन सह संयुक्तम् रावणम् राक्षसेश्वरम्। अन्येन युध्यमानस्य न युक्तमभिधावनम्। रावणोऽथ महातेजास्तम् शृङ्गम् सप्तभिः शरैः। आजघानसुतीक्ष्णाग्रैस्तद्विकीर्णम् पपातः। तद्विकीर्णम् गिरेः शृङ्गम् दृष्ट्वा हरिचमूपतिः। कालाग्निरिव जज्वालकोपेन परवीरः। सोऽश्वकर्णद्रुमाञ्छालांश्चूतांश्चापि सुपुष्पितान्। अन्यांश्च विविधान् वृक्षान् नीलश्चिक्षेप संयुगे। सतान् वृक्षान् समासाद्य प्रतिचिच्छेद रावणः। अभ्यवर्षच्च घोरेण शरवर्षेण पावकिम्। अभिवृष्टः शरौघेण मेघेनेव महाचलः। ह्रस्वम् कृत्वा ततो रूपम् ध्वजाग्रे निपपातः। पावकात्मजमालोक्य ध्वजाग्रे समवस्थितम्। जज्वाल रावणः क्रोधात् ततो नीलो ननाद च। ध्वजाग्रे धनुषश्चाग्रे किरीटाग्रे च तम् हरिम्। लक्ष्मणोऽथ हनूमांश्च रामश्चापि सुविस्मिताः। रावणोऽपि महातेजाः कपिलाघवविस्मितः। अस्त्रमाहारयामास दीप्तमाग्नेयमद्भुतम्। ततस्ते चुक्रुशुर्हृष्टा लब्धलक्षाः प्लवङ्गमाः। नीललाघवसम्भ्रान्तम् दृष्ट्वा रावणमाहवे। वानराणाम् च नादेन संरब्धो रावणस्तदा। सम्भ्रमाविष्टहृदयो न किञ्चित् प्रत्यपद्यत। आग्नेयेनापि संयुक्तम् गृहीत्वा रावणः शरम्। ध्वजशीर्षस्थितम् नीलमुदैक्षत निशाचरः। ततोऽब्रवीन्महातेजा रावणो राक्षसेश्वरः। कपे लाघवयुक्तोऽसि मायया परया सह। जीवितम् खलु रक्षस्व यदि शक्तोऽसि वानर। तानि तान्यात्मरूपाणि सृजसि त्वमनेकशः। तथापि त्वाम् मया मुक्तः सायकोऽस्त्रप्रयोजितः। जीवितम् परिरक्षन्तम् जीविताद्भ्रंशयिष्यति। एवमुक्त्वा महाबाहू रावणो राक्षसेश्वरः। सन्धाय बाणमस्त्रेण चमूपतिमताडयत्। सोऽस्त्रमुक्तेन बाणेन नीलो वक्षसि ताडितः। निर्दह्यमानः सहसा सपपात महीतले। पितृमाहात्म्यसंयोगादात्मनश्चापि तेजसा। जानुभ्यामपतद्भूमौ न तु प्राणैर्वियुज्यत। विसंज्ञम् वानरम् दृष्ट्वा दशग्रीवो रणोत्सुकः। रथेनाम्बुदनादेन सौमित्रिमभिदुद्रुवे। आसाद्य रणमध्ये तम् वारयित्वा स्थितोज्ज्वलन्। धनुर्विस्फारयामास राक्षसेन्द्रः प्रतापवान्। तमाह सौमित्रिरदीनसत्त्वो विस्फारयन्तम् धनुरप्रमेयम्। अवेहि मामद्य निशाचरेन्द्र न वानरांस्त्वम् प्रति योद्धुमर्हसि। स तस्य वाक्यम् प्रतिपूर्णघोषम् ज्याशब्दमुग्रम् च निशम्य राजा। आसाद्य सौमित्रिमुपस्थितम् तम् रोषान्वितम् वाचमुवाच रक्षः। दिष्ट्यासि मे राघव दृष्टिमार्गम् प्राप्तोऽन्तगामी विपरीतबुद्धिः। अस्मिन् क्षणे यास्यसि मृत्युलोकम् संसाद्यमानो मम बाणजालैः। तमाह सौमित्रिरविस्मयानो गर्जन्तमुद्धृत्तशिताग्रदंष्ट्रम्। राजन्न गर्जन्ति महाप्रभावा विकत्थसे पापकृताम् वरिष्ठा। जानामि वीर्यम् तव राक्षसेन्द्रबलम् प्रतापम् च पराक्रमम् च। अवस्थितोऽहम् शरचापपाणिरागच्छ किम् मोघविकत्थनेन। स एव मुक्तः कुपितः ससर्ज रक्षोऽधिपः सप्तशरान् सुपुङ्खान्। तान् लक्ष्मणः काञ्चन चित्रपुङ्खैश्चिच्छेदबाणैर्निशिताग्रधारैः। तान् प्रेक्षमाणः सहसा निकृत्तान् निकृत्तभोगानिव पन्नगेन्द्रान्। लङ्केश्वरः क्रोधवशम् जगाम ससर्ज चान्यान् निशितान् पृषत्कान्। स बाणवर्षम् तु ववर्ष तीव्रम् रामानुजः कार्मुकसम्प्रयुक्तम्। क्षुरार्धचन्द्रोत्तमकर्णिभल्लैः शरांश्च चिच्छेदन चुक्षुभे च। स बाणजालान्यपि तानि तानि मोघानि पश्यंस्त्रिदशारिराजः। विसिस्मिये लक्ष्मणलाघवेन पुनश्च बाणान्निशितान् मुमोच। स लक्ष्मणश्चापि शिताञ्छिताग्रान् महेन्द्रतुल्योशनि भीमवेगान्। सन्धाय चापे ज्वलनप्रकाशान् ससर्ज रक्षोऽधिपतेर्वधाय। स तान् प्रचिच्छेद हि राक्षसेन्द्रः शिताञ्छरान् लक्ष्मणमाजघान। शरेण कालाग्निसमप्रभेण स्वयम्भुदत्तेन ललाटदेशे। स लक्ष्मणो रावणसायकार्तश्च चालचापम् शिथिलम् प्रगृह्य। पुनश्च संज्ञाम् प्रतिलभ्य कृच्छ्राच्चिच्छेद चापम् त्रिदशेन्द्रशत्रोः। निकृत्तचापम् त्रिभिराजघान बाणैस्तदा दाशरथिः शिताग्रैः। ससायकार्तो विचचाल राजा कृच्छ्राद्यसंज्ञाम् पुनराससाद। सकृत्तचापः शरताडितश्च मेदार्द्रगात्रो रुधिरावसिक्तः। जग्राह शक्तिम् स्वयमुग्रशक्तिः स्वयम्भुदत्ताम् युधि देवशत्रुः। सताम् सधूमानलसन्निकाशाम् वित्रासनाम् संयति वानराणाम्। चिक्षेपशक्तिम् तरसा ज्वलन्तीम् सौमित्रये राक्षसराष्ट्रनाथः। तामापतन्तीम् भरतानुजोऽस्त्रैर्जघानबाणैश्च हुताग्निकल्पैः। तथापि सा तस्य विवेशशक्तिर्भुजान्तरम् दाशरथेर्विशालम्। सशक्तिमान् शक्तिसमाहतः सञ्जज्वालभूमौ स रघुप्रवीरः। तम् विह्वलन्तम् सहसाभ्युपेत्य जग्राह राजा तरसा भुजाभ्याम्। हिमवान्मन्दरो मेरुस्त्रैलोक्यम् वासहामरैः। शक्यम् भुजाभ्यामुद्धर्तुम् न शक्यो भरतानुजः। शक्त्या ब्राह्म्या तु सौमित्रिस्ताडितोऽपि स्तनान्तरे। विष्णोरमीमांस्य भागमात्मानम् प्रत्यनुस्मरत्। ततो दानवदर्पघ्नम् सौमित्रिम् देवकण्टकः। तम् पीडयित्वा बाहुभ्याम् न प्रभुर्लङ्घने भवत्। ततः क्रुद्धो वायुसुतो रावणम् समभिद्रवत्। आजघानोरसि क्रुद्धो वज्रकल्पेन मुष्टिना। तेन मुष्टिप्रहारेण रावणो राक्षसेश्वरः। जानुभ्यामगमद्भूमौ चचाल च पपात च। आस्यैश्च नेत्रैः श्रवणैः पपात रुधिरम् बहु। विघूर्णमानो निश्चेष्टो रथोपस्थ उपाविशत्। विसंज्ञो मूर्च्छितश्चासीन्न च स्थानम् समालभत्। विसंज्ञम् रावणम् दृष्ट्वा समरे भीमविक्रमम्। ऋषयो वानराश्चैव नेदुर्देवाश्च सासुराः। हनूमानथ तेजस्वी लक्ष्मणम् रावणार्दितम्। आनयद्राघवाभ्याशम् बाहुभ्याम् परिगृह्यतम्। वायुसूनोः सुहृत्वेन भक्त्या परमया च सह। शत्रूणामप्यकम्प्योऽपि लघुत्वमगमत्कपेः। तम् समुत्सृज्य सा शक्तिः सौमित्रिम् युधि निर्जितम्। रावणस्य रथे तस्मिन् स्थानम् पुनरुपागमत्। रावणोऽपि महातेजाः प्राप्य संज्ञाम् महाहवे। आददे निशितान् बाणान् जग्राह च महद्धनुः। आश्वस्तश्च विशल्यश्च लक्ष्मणः शत्रुसूदनः। विष्णोर्भागममीमांस्यमात्मानम् प्रत्यनुस्मरन्। निपातितमहावीराम् वानराणाम् महाचमूम्। राघवस्तुरणे दृष्ट्वा रावणम् समभिद्रवत्। अथैनमनुसङ्क्रम्य हनूमान् वाक्यमब्रवीत्। मम पृष्ठम् समारुह्य राक्षसम् शास्तुमर्हसि। विष्णुर्यथा गरुत्मन्तमारुह्यामरवैरिणम्। तच्छ्रुत्वा राघवो वाक्यम् वायुपुत्रेण भाषितम्। अथारुरोह सहसा हनूमन्तम् महाकपिम्। रथस्थम् रावणम् सङ्ख्ये ददर्श मनुजाधिपः। तमालोक्य महातेजाः प्रदुद्रावस रावणम्। वैरोचनमिव क्रुद्धो विष्णुरभ्युद्यतायुधः। ज्याशब्दमकरोत्तीव्रम् वज्रनिष्पेषनिष्ठुरम्। गिरा गम्भीरया रामो राक्षसेन्द्रमुवाचः। तिष्ठ तिष्ठ मम त्वम् हि कृत्वा विप्रियमीदृशम्। क्व नु राक्षसशार्दूल गत्वा मोक्षमवाप्स्यसि। यदीन्द्रवैवस्वत भास्करान् वा स्वयम्भुवैश्वानरशङ्करान् वा। गमिष्यसि त्वम् दशधा दिशो वा तथापि मेनाद्य गतो विमोक्ष्यसे। यश्चैष शक्त्या निहतस्त्वयाद्य गच्छन् विषादम् सहसाभ्युपेत्य। स एष रक्षो गणराजमृत्युः स्वपुत्रपौत्रस्य तवाद्य युद्धे। एतेन चात्यद्भुतदर्शनानि शरैर्जनस्थानकृतालयानि। चतुर्दशान्यात्तवरायुधानि रक्षः सहस्राणि निषूदितानि। राघवस्य वचः श्रुत्वा राक्षसेन्द्रो महाबलः। वायुपुत्रम् महावेगम् वहन्तम् राघवम् रणे। रोषेण महताविष्टः पूर्ववैरमनुस्मरन्। आजघान शरैर्दीप्तैः कालानलशिखोपमैः। राक्षसेनाहवेतस्य ताडितस्यापि सायकैः। स्वभावतेजो युक्तस्य भूयस्तेजोऽभ्यवर्धत। ततो रामो महातेजा रावणेन कृतव्रणम्। दृष्ट्वा प्लवगशार्दूलम् क्रोधस्य वशमेयिवान्। तस्यापि सङ्क्रम्य रथम् सचक्रम् साश्वध्वजच्छत्रमहापताकम्। ससारथिम् साशनिशूलखड्गम् रामः प्रतिच्छेदशितैः शराग्रैः। अथेन्द्रशत्रुम् तरसा जघान बाणेन वज्राशनिसन्निभेन। भुजान्तरे व्यूढसुजातरूपे वज्रेण मेरुम् भगवानिवेन्द्रः। यो वज्रपाताशनिसन्निपातान्न चुक्षुभेनापि चचाल राजा। स रामबाणाभिहतो भृशार्तश्चचाल चापम् च मुमोच वीरः। तम् विह्वलन्तम् प्रसमीक्ष्य रामः समाददे दीप्तमथार्धचन्द्रम्। तेनार्कवर्णम् सहसा किरीटम् चिच्छेद रक्षोऽधिपतेर्महात्मा। तन्निर्विशाशी विषसन्निकाशम् शान्तार्चिषम् सूर्यमिवा प्रकाशम्। गतश्रियम् कृत्तकिरीटकूटमुवाच रामो युधि राक्षसेन्द्रम्। कृतम् त्वया कर्म महत्सु भीमम् हतप्रवीरश्च कृतस्त्वयाहम्। तस्मात् परिश्रान्त इति व्यवस्य न त्वाम् शरैर्मृत्युवशम् नयामि। प्रयाहि जानामि रणार्दितस्त्वम् प्रविश्य रात्रिम् चर राजलङ्काम्। आश्वस्य निर्याहि रथी च धन्वी तदा बलम् प्रेक्ष्यसि मे रथस्थः। स एव मुक्तो हतदर्पहर्षो निकृत्तचापः स हताश्वसूतः। शरार्दितो भग्नमहाकिरीटो विवेश लङ्काम् सहसा स्म राजा। तस्मिन् प्रविष्टे रजनीचरेन्द्रे महाबले दानवदेव शत्रौ। हरीन् विशल्यान् सह लक्ष्मणेन चकार रामः परमाहवाग्रे। तस्मिन् प्रभग्ने त्रिदशेन्द्रशत्रौ सुरासुरा भूतगणादिशश्च। ससागराः सर्षिमहोरगाश्च तथैव भूम्यम्बुचराः प्रहृष्टाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 69तमः सर्गः।